षोडशस्तबकः अध्यात्मशक्तिवैभवं कुमारललितावृत्तम्। महोविहितमोहं महेशमहिलायाः स्मितं मितनुतान्मे गुहेषु महमह्यम्। यद्बहुलगोलं जगल्लघुददाना पितामहमुखैरव्यखण्डितविधाना अदुष्टचरितेभ्यः शुभान्यभिदधाना कुलानि मलिनानां हतानि विदधाना दुकूलमरणांशु प्रभं परिदधाना हरस्य रजदात्रि क्षितीशतुरधीना मुनीन्द्रकृततन्त्र प्रसिद्धबहुदाना उमाबलमलं न स्तनोत्वतुलमाना निरस्तविषयाम्य दधाति मतिकीलां समस्तजगदीशि धृतिस्तव मतेयम्। श्रुता प्रवणचित्तं स्मृता नरमपापं धृता हृदि विधत्सि गतस्वपरभावम्। अहम् अतितटिन्या सतामवनिमूलं त्वमेव किल सेयं महर्षिरमनोक्तिः। अहम् अतिलताया स्तयीशवधुकन्दे स्थितो बभुवनस्य प्रविन्दति रहस्यम्। यदेतदखिलाम्ब प्रसिद्धमिव दृश्यं तवैव किल जालं गतो भणति मूलं। प्रपश्यसि पराची जगद्विविधभेदं स्वतः किमपि नान्या प्रतीचि पुरतस्ते। स्तुता भवसि शश्वतृता च भजने त्वं धृता भवसि योगी तथा भवसि बोधे। स्तुता दिशसि कामं स्मृता हरसि पापं धृतास्यधिकशक्त्यै तथा भवसि मुक्त्यै। विशुध्यति यताशी प्रमाद्यति न शुद्धः प्रमादरहितस्य स्फुटे लससि कञ्जे। स्फुटं यदि सरोजं नटीव पटुनाट्यं करोषि यत बुद्धे जगज्जननि शेषे। शिरोगतमिदं नः प्रफुल्लमयि पद्मम् अनल्पमकरन्दं तमम्ब भवभृङ्गी। सरोजमतुदन्ती पिबाम्बमकरन्दं महामधुकरे त्वं भजेर्मदममन्दम्। अमङ्गलमितः प्राक् मयि यशवधुभुक्तम् इतः परममेयि सुखान्यनुभवत्वम्। अहं कृतिवशान्मे चिदीश्वरि पुराभूत् तवाभवदिदानीं ममास्ति न विभुत्वम्। यदा भवदीयं मे तदान्मभवदात्यं तवेश्वरि भवन्ति भुनक्तुषमिदानीं। करोति यमहन्ता विवादमधुनापि तथापि पुरतस्ते महेश्वरि विवेय। इयं च तव बुद्धिर्यतो भवति वृत्तिः इमामपि कुरुस्वां क्षमावति विरोषा। सुधाब्धिरिह माता स्तरङ्गशतमाली चिदभ्रपुरमत्र प्रभापदमलभ्रम्। कुरु त्वमिदमेकं निजालय शतेषु सवित्रिविहरास्मिन् यथेष्टमयि देहे। कुमारललितानां कृतिर्गण
कपद्दिदयितायाः इति श्रीमहर्षिरमन् भगवत्पादान्तिने वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतिमुनेः कृत उमासहस्रे षोडशस्तवकसमाप्तः इति चतुर्थं शतकम्। श्रीरमणार्पणमस्तु।